श्रीचन्द्रस्तोत्रम्। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च
त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे। विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे। विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे। विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे। विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं
निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि
सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस् तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस् तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस् तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस् तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः
दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सोमकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं
पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। इति श्री चन्द्रस्तोत्रं सम्पूर्णम्।